तिरंतरिक्षामदितिर्जमाता स पिता स पुत्रः विश्वेदेवायदिति पञ्चजना अदितिरजातमदितिरजनितं महा ॐ देवो शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्ति विश्वदेवा शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि ॐ जतो जतः समीहसे ततो नो यभयं कुरु शन्यः कुरु प्रजाभ्यो यभयं नः पशुभ्यः ओम श्रीमन्महागणाधिपते नमः लक्ष्मीनारायणाभ्यां नमः महेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सतीपुरन्दराभ्यां नमः मातृपितृकनकवदेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः स्थानदेवताभ्यो नमः ये तत्प्रधानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्रह्मणेभ्यो नमः सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः। ओम सुमुख शैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनाशकः धूम्रकेतु गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि